नागो शक्यमुपसेदिमा वयं देवानायो हृदिरन्तु जीवसे तान् पूर्वयानि विदाहुमहि वयं भगं मित्रमदिते तच्छमस्त्रिदं अर्यमणं वरुणगुं सोममस्विना सरस्वती नः सुभगामयस्करत तन्नो वातो वयो वा तन्नो वातो वयो भुवातु भेषजं तन्माता वृधवी तद्विदाद्योः तद्रावाणः सोमसुतो वयो भुवसदस्विना शुडुदन्धिश्रियायुवं तमीशानं जगतसुखस्पतिं धियं जिन्वमशेहुमहि वयं उखानो यथा वेदसामसदवृते रक्षिता प्रायुरदधः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु श्रीखदस्वामरुतः दृश्यमातरः सुभञ्जावानो विधते कुचकमयः अग्निजिह्वानवः सौरचक्षुषो विश्वेनो देवा अवसादमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवासो सपनोभिर्वशेमहि देवहि तञ्जदायुः शतमिन्नु शरदो अन्ति देवाय त्राणचक्राजधन्करो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्या हिरीखतार्युर्गन्तो अदितिभ्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनेत्वं माद्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुव्रजाभ्यो भयं नः वसुभ्यः स्वामी देव सवितुर्दूरितानि परासुर यजभद्रा तन्नया स्वस्ति श्रीमन्महागणाधिपतये नमः। पुनः हमें अक्षत पुष्प लेना है और सभी को सर झुका करके नमस्कार करना है। ओम स्वस्ति श्रीमन्महागणाधिपतये नमः। श्री लक्ष्मी नारायणाभ्यां श्री उमा महेश्वराभ्यां श्री वाणी हिरण्यगर्भाभ्यां श्री सचिपुरन्दराद्याभ्यां श्री इष्टदेवताभ्यो श्री कुलदेवताभ्यो श्री ग्राम देवताभ्यो श्री स्थान देवताभ्यो सर्वेभ्यो देवेभ्यो सर्वेभ्यो देवी सर्वेभ्यो ब्राह्मणेभ्यो सर्वेभ्यो आचार्यभ्यो गंगादिनदिभ्यो सप्तसागरेभ्यो सर्वेभ्यो तीर्थेभ्यो सर्वे तीर्थानि परात्परगुरुभ्यो परमेष्ठगुरुभ्यो श्री सद्गुरुचरण कमलेभ्यो एतत्कर्म प्रधान श्रीवास्तुनारायण देवताभ्यो नमो नमः। पुण्यं पुण्याहं दीर्घमायुरस्वति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्य